त्रिधरं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारं एकबिल्वं शिवार्पणं त्रिशाकैर्बिल्वपत्रैश्च अच्युतैः कोमलैः शुभैः शिवपूजां करिष्यामि एकबिल्वं शिवार्पणम् अखण्डबिल्वपत्रेण पूजितं नन्दिकेश्वरं शुध्यन्ति सर्वपापैः एकबिल्वं शिवार्पणं सालग्रामशिलामेकं जातुविप्रायोत्तरे कोट्योमयज्ञमहापुण्यम् एकबिल्वं शिवार्पणं दण्डिकोटिसहस्राणि वाजपेयशतानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणं पार्वत्या स्वेदसञ्जातं महादेवस्य च प्रियं बिल्ववृक्षं नमस्यामि एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणं मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय एकबिल्वं शिवार्पणं बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविमुक्ता शिवलोकमवाप्नुयात्। महादेवस्य च प्रियं बिल्ववृक्षं नमस्यामि एकबिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणं मूलतो ब्रह्मरूपाय मध्यतो विष्णुरूपिणे अग्रतः शिवरूपाय एकबिल्वं शिवार्पणं बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ सर्वपापविमुक्ता शिवलोकमवाप्नुयात्। नीलू को बैठी वीडियो